नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। दास्य देवता इत्यत्र देवता विशिष्टं देयं प्रत्ययार्थः। ऐन्द्रं वैश्वदेवी इत्यादौ इन्द्रादेः देवतात्वेन देवतात्व उपस्थापकान्तराभावात् तेन रूपेण उपस्थितये शक्तिकल्पनावश्यकत्वात्। दास्य देवता सा अस्य देवता इत्यर्थे कः प्रत्ययः अण् प्रत्ययः विधीयते। तत्र प्रत्ययार्थः कः इति प्रश्नः। प्रत्ययार्थः कः इति प्रश्नः। सा अस्य देवता इत्यर्थे देवता विशिष्टं देयं प्रत्ययार्थः। देवता विशिष्टं देयं प्रत्ययार्थः भवति। नाम इंद्रो देवता अस्य इत्यर्थे ऐन्द्रम् ऐन्द्रं हविः देवता विशिष्टं हविः देवता विशिष्टं देयं प्रत्ययार्थः देयं हविः। अतएव इन्द्रो देवता अस्य इत्यर्थे ऐन्द्रं हविः। ऐन्द्रं वैश्वदेवी इत्यादौ इन्द्रादेः देवतात्व उपस्थापकान्तराभावात् तेन रूपेण उपस्थितये शक्तिकल्पनावश्यकत्वात्। तत्र देवता विशिष्टे देये खलु प्रत्ययार्थः इति। इन्द्रशब्दादेव इन्द्रः नाम कः देवता। पुनः देवतात्वेन रूपेण प्रतीत्यर्थं प्रत्ययः कुतः अवगतम्। ऐन्द्रं हविः इत्यत्र इन्द्रो देवता अस्य इत्यर्थे अनेन सूत्रेण अण् प्रत्यये ऐन्द्रं हविः इति। प्रत्ययार्थः कः देवता विशिष्टं देयं प्रत्ययार्थः। देवता विशिष्टं तत्र इन्द्र इति प्रातिपदिकमस्ति खलु। इन्द्रशब्दस्य अर्थः कः देवता। तत एव सिद्धे सति किमर्थं पुनः तत्र प्रत्ययार्थः तथा स्वीकर्तव्यः इति प्रश्नः। दास्य देवता इति सूत्रेण इन्द्रो देवता अस्य इत्यर्थे प्रथमान्तात् अस्य देवता इत्यर्थे अण् प्रत्ययः विधीयते। यद्यपि अस्य इत्यत्र प्रत्ययार्थत्वात् इन्द्रो तस्यापत्यम् उपगोः अपत्यम् औपगः नाम षष्ठ्यन्तात् खलु। एवमेव अत्रापि इन्द्रो देवता अस्य इत्यस्ति। अस्य इत्यनेन किं लभ्यते अस्य इति प्रत्ययार्थः। इन्द्रो देवता अस्य इत्यत्र अस्य इति प्रत्ययार्थः भवति। अतः अस्य इति प्रत्ययार्थः खलु। अत्र का विभक्तिः अस्य इति षष्ठी। षष्ट्यर्थः कः सम्बन्धः खलु। षष्ट्यर्थः सम्बन्धः। सम्बन्धस्य प्राधान्यात् सम्बन्धे एव प्रत्ययविधानम् आवश्यकम्। षष्ट्यर्थस्य प्राधान्यात् सा अस्य देवता इत्यर्थे खलु विधानं भवति। अस्य इति षष्ठी। अतः षष्ट्यर्थः कः सम्बन्धः। अतः सम्बन्धस्यैव प्राधान्यात् तत्रैव सम्बन्धे एव प्रत्ययविधानम् इति
यद्यपि लभ्यते एवं न वा तथापि इंद्रो देवता अस्य इत्यर्थे किं रूपम् ऐन्द्रं हविः यद्यपि सम्बन्धे एव प्रत्ययः इत्यर्थः लभ्यते अथापि ऐन्द्रं हविः ऐन्द्रं हविः इति सामानाधिकरण्यमस्ति सामानाधिकरण्यानुरोधात् तस्य किं द्रव्यवाचित्वं स्वीक्रियते तस्य द्रव्यवाचित्वं स्वीक्रियते सास्य देवता इत्यत्र देवता विशिष्टं देयं प्रत्ययार्थः इति अनन्तरं कः प्रश्नः उक्तः देवता केन लभ्यते इन्द्रपदादेव लभ्यते खलु पुनः तत्र प्रत्ययः कुतः इति चेत् ऐन्द्रं हविः इत्यत्र नाम ऐन्द्रं हविः इत्यनेन किं लभ्यते इन्द्रो देवता अस्य खलु ऐन्द्रं हविः इत्यत्र देवता अस्ति खलु देवता कथं लभ्यते इन्द्र इति प्रकृतिरस्ति खलु प्रकृत्या एव लभ्यते खलु एवं न वा इन्द्रो देवता अस्य इत्यर्थे ऐन्द्रं हविः इत्यनेन देवता इदानीं मम प्रश्नः कः इति चेत् देवतात्वम् इन्द्र इति प्रातिपदिकादपि लभ्यते खलु एवं प्रश्नः अवगतः ऐन्द्रं हविः इत्यादौ देवतायाः इन्द्रादिप्रकृत्येव लाभः अस्ति एवं न वा देवतायाः इन्द्रादिप्रकृत्येव लाभः अस्ति इति कृत्वा पुनः तदर्थान्तर्भावेण तद्धितप्रत्ययस्य शक्तिः कुतः स्वीकार्यः एवं अवगतं वा तं मनसि निधाय लिखति ऐन्द्रं वैश्वदेवीत्यादौ इन्द्रादेः देवतात्व उपस्थापकान्तराभावात् तेन रूपेण उपस्थितये नाम इन्द्र इति प्रातिपदिकात् किम् उपस्थाप्यते चिन्तितम् अस्माभिः न इन्द्रत्वमेव अवगतम् देवतात्वेन रूपेण उपस्थापकं नास्ति इन्द्र इति प्रातिपदिकात् इन्द्रत्वेन रूपेण उपस्थितिरस्ति देवतात्वेन उपस्थितिः तावत् प्रत्ययोत्पत्तेः परमेव प्रश्नः तथा आसीत् पूर्वं किमर्थं भोः इन्द्र इति प्रकृत्यैव देवतायाः लाभसम्भवे तत्र किमर्थं शक्तिः इति सत्यं भोः परन्तु तथा वक्तुं न शक्यते इन्द्र इति प्रातिपदिकात् देवतात्वं न लभ्यते इन्द्रत्वमेव लभ्यते ऐन्द्रं वैश्वदेवीत्यादो इन्द्रादेः देवतात्व उपस्थापकान्तराभावात् तेन रूपेण देवतात्वेन रूपेण उपस्थितये शक्तिः शक्तिकल्पनस्य आवश्यकत्वात् कुत्र प्रत्यये एवं ऐन्द्रं हविः इति सामानाधिकरण्यानुरोधात् तस्य द्रव्यवाचित्वम् आस्थीयते ऐन्द्रं हविः इत्यादो देवतायाः इन्द्रादिप्रकृत्यैव नाम इन्द्र इति प्रातिपदिकादेव किं लभ्यते देवतायाः लाभसम्भवे पुनः तदर्थान्तर्भावेन तद्धितस्य शक्तिस्वीकारः अनावश्यकः खलु इति प्रश्ने तत् समाधानमुक्तं देवतात्वेन रूपेण तत्र उपस्थितिः नास्ति इन्द्रत्वेनैव रूपेण तत्र उपस्थितिः भवति अतः इन्द्रादिपदात् इन्द्रत्वेन रूपेण देवतायाः उपस्थानेपि देवतात्वेन रूपेण उपस्थितिः नास्ति एवं भेदः अवगतो वा इन्द्रादिपदात् इन्द्रत्वेन रूपेण देवतायाः उपस्थानेपि देवतात्वेन रूपेण उपस्थितिः नास्ति तदेव लिखति इन्द्रादिपदात् नाम इन्द्रादिपदात् इन्द्रत्वेन रूपेण देवतायाः उपस्थानेपि देवतात्वेन रूपेण देवतायाः उपस्थापकपदान्तराभावात्
अतः इन्द्रा इति अनन्तरं किमपि पदं नास्ति इति कृत्वा देवतात्वेन रूपेण प्रतीतिः न भवति इति कृत्वा तत्र प्रत्ययः अवश्यं स्वीकर्तव्य एव। अत एव नाम देवतात्वेन रूपेण प्रतीतिः अस्ति इति कृत्वैव आमिक्षां देवतां युक्तां वदत्यैवेष तद्धितः। एष तद्धितः आमिक्षां देवतायुक्तां वदति। आमिक्षापदसान्निध्यात् तस्यैव विषयार्पणम्। केवलात् देवतावाची तद्धितोऽग्नेः तद्धितः अग्नेः समुच्चरन् नान्ययुक्तो अग्निदेवत्यं प्रतिपादयितुं क्षमः इति मीमांसकैरपि उक्तम् इत्याशये नाह। अत एव नाम इन्द्रशब्दात् इन्द्रत्वेन रूपेण देवतायाः उपस्थापनेऽपि देवतात्वेन रूपेण देवतायाः उपस्थापकं नास्ति इति कृत्वा तत्र शक्तिः अवश्यं कल्पनीया। अतः देवतात्वेन रूपेणेव उपस्थापनं भवति इति कृत्वा इदानीं प्रत्ययस्य कुत्र शक्तिः कल्पिता? प्रत्ययस्य देवताविशिष्टद्रव्यवाचकत्वं। प्रत्ययस्य नाम तद्धितप्रत्ययस्य अण्प्रत्ययस्य देवताविशिष्टद्रव्यवाचकत्वं। देये शक्तिः। कस्मिन् शक्तिः? देवताविशिष्ट द्रव्ये। द्रव्यं किमत्र? हविः। इन्द्रो देवता अस्य इत्यर्थे ऐन्द्रं हविः। मूले अस्ति खलु अर्थः देयं प्रत्ययार्थः इति। प्रत्ययस्य देवताविशिष्टद्रव्यवाचकत्वं देवताविशिष्टद्रव्यवाचकत्वं भवति। तत्र आमिक्षाम् इत्यस्ति। तत्र वैश्वदेवी इत्यस्ति। विश्वे वैश्वदेवी इत्यत्र तद्धितप्रत्ययः अस्ति खलु। वैश्वदेवी इत्यत्र विश्वपदोत्तरं श्रूयमाणः तद्धितः वैश्वदेवी इत्यत्र तद्धितप्रत्ययः कस्मिन्नर्थे? सास्य देवता इति सूत्रेणेव अण्प्रत्ययः तत्र। वैश्वदेवी इत्यत्र श्लोकं पश्यन्तु। आमिक्षां देवतायुक्तां वदत्ये एष तद्धितः। एषः नाम वैश्वदेवी इत्यस्ति खलु। विश्वदेवपदोत्तरं श्रूयमाणः तद्धितः। तद्धितः नाम कः प्रत्ययः? सास्य देवता इति सूत्रेण विहितः अण्प्रत्ययः। देवतायुक्तां नाम विश्वदेवताकाम् आमिक्षाम्। आमिक्षा नाम भवति खलु तप्ते पयसि दध्यानयति। पयः भवति, उष्णं क्रियते, उष्णीक्रियते, तत्र किञ्चित् दधि स्थाप्यते। किं भवति परिणामः? दधिरूपेण। तदेव आमिक्षा। तत्र व्याख्याने अस्ति वा? तप्ते पयसि इति लिखितं वा? पश्यन्तु कुत्रापि। तप्ते पयसि दध्यानयति सा वैश्वदेव्यामिक्षा इति। अस्तु, चिन्ता नास्ति। अतः आमिक्षा नाम तप्ते पयसि दध्यानयति नाम तप्ते पयसि किञ्चित् दधि स्थाप्यते चेत् कठिनरूपेण भवति दधि। सा आमिक्षा इति। वदत्यैवेष तद्धितः नाम देयं हविः। एवम् आमिक्षां देवतायुक्तां वदत्यैवेष तद्धितः। आमिक्षापदसान्निध्या तस्यैव विषयार्पणं भवति। तस्यैव नाम आमिक्षापदस्यैव विषयार्पणं भवति। विषयार्पणं नाम विषयसमर्पकत्वं। विषयार्पणं नाम विषयसमर्पकत्वं भवति। स्वार्थस्य आमिक्षारूपस्य विश्वदेवदेवताकत्वप्रतिपादन विषयता समर्पकत्वम् इत्यर्थः। अनन्तरं केवलात् देवतावाची तद्धितः अग्नेः। केवलात् नाम सोमादिपद असमभिव्याहृतात्। केवलात् नाम केवल प्रातिपदिकात्। सोमादिपद असमभिव्याहृतात् अग्नेः। अग्नेः नाम अग्निशब्दात् समुच्चरन्। समुच्चरन् नाम परत्वेन उच्चार्यमाणः देवतार्थकः तद्धितः। किम्? अग्नेः समुच्चरन्। किमस्ति मूले?
तदेव अस्ति खलु अग्नेः इत्युक्ते अग्निशब्दात् अग्नेः नाम पञ्चमी अग्निशब्दात् समुच्चरन् नाम परत्वेन उच्चार्यमाणः देवतावाचिकः तद्धितः अतः देवताविशिष्टं देयं प्रत्ययार्थः भवति कस्य कस्य प्रत्ययस्य देवताविशिष्टं देयं प्रत्ययार्थः अहम् आलोचयति देवताविशिष्टं देयं कस्य अर्थः अदे मूले अस्ति खलु भोः तास्य देवता इत्यत्र देवताविशिष्टं देयं प्रत्ययार्थः इति अस्ति खलु परन्तु अत्र बहवः विकल्पाः सन्ति देवताविशिष्टं देयं प्रत्ययार्थः इत्येव वक्तुं शक्यते वा इत्यत्र बहवः विकल्पाः सन्ति पुस्तकम् अस्ति खलु लिखन्तः वदामि प्रायः त्रयोदश भेदाः भवन्ति अत्र देवताविशिष्टं देयं प्रत्ययार्थः इति अस्माभिः ग्रन्थतः उच्यते परन्तु अस्मिन् विषये ऐकमत्यं नास्ति शास्त्रकाराणां लिखन्तु देवताविशिष्टे देयविषये आमिक्षादो प्रत्ययस्य शक्तिः देवताविशिष्टे देयविषये आमिक्षादो प्रत्ययस्य शक्तिः देवताविशिष्टे देयविषये आमिक्षादो प्रत्ययस्य शक्तिः नाम देवताविशिष्टे देयविषये नाम कुत्र ऐन्द्रं हविः आमिक्षादो नाम वैश्वदेव्यामिक्षा इत्यत्र देवताविशिष्टे देयविशेषे नाम कुत्र ऐन्द्रं हविः आमिक्षादो नाम वैश्वदेव्यामिक्षा इत्यत्र द्वितीयं तु प्रत्ययस्य देये शक्तिः प्रत्ययस्य देये शक्तिः देवतात्वे निरूढलक्षणा प्रत्ययस्य देये शक्तिः देवतात्वे निरूढलक्षणा इति द्वितीयः तृतीयः भवति तद्धितार्थः देयविशेष एव तद्धितार्थः देयविशेष एव भवति तद्धितार्थः द्रव्यविशेष एव भवति देवतात्वं तावत् प्रकृतिप्रत्ययार्थयोः संसर्गः देवतात्वं तावत् प्रकृतिप्रत्ययार्थयोः संसर्गः इति तृतीयः पक्षः अनन्तरं देवतात्वं तद्धितार्थः देयस्य आक्षेपलभ्यत्वमिति चतुर्थः देवतात्वं तद्धितार्थः देयस्य आक्षेपलभ्यत्वमिति चतुर्थः नाम देयस्य आक्षेपलभ्यत्वम् आक्षेपो नाम येन विना यदनुपपन्नं तत्तेनाक्षिप्यते उदाहरणं येन विना यदनुपपन्नं तत्तेनाक्षिप्यते पीनो देवदत्तः दिवा न भुङ्क्ते देवदत्तः अस्ति देवदत्तः पीनः अस्ति पीनः नाम स्थूलः सः दिवा न भुङ्क्ते परन्तु
दिवा भोजनं न करोति चेदपि कथं स्थूलत्वम् आयाति? येन विना यदनुपपन्नं तत् तेनाक्षिप्यते। येन विना रात्रिभोजनं विना यदनुपपन्नं स्थूलत्वम् अनुपपन्नं तत् स्थूलत्वं किमाक्षिप्यते? रात्रिभोजनम् आक्षिप्यते। नाम प्रातःकालिकं माध्याह्निकं मिलित्वा रात्रावेव करोति, सर्वं मिलित्वा एकवारमेव करोति इत्यर्थः आक्षेपः। अतः देवतात्वं तथितार्थः देयस्य आक्षेपलभ्यत्वम् चतुर्थः भवति। अनन्तरं प्रत्ययस्य देवतात्व विशिष्ट तत्तद्व्यक्तित्वादौ शक्तिः। प्रत्ययस्य देवतात्व विशिष्ट तत्तद्व्यक्तित्वादौ शक्तिः। प्रत्ययस्य देवतात्व विशिष्ट तत्तद्व्यक्तित्वादौ शक्तिः। व्यक्तिलाभस्तु आक्षेपात्। व्यक्तिलाभस्तु आक्षेपात् इति पंचमः। अनन्तरं प्रत्ययस्य तत्तद्व्यक्तित्वादेव शक्तिः। प्रत्ययस्य तत्तद्व्यक्तित्वादेव शक्तिः। देवतात्वे निरूढलक्षणा। देवतात्वे निरूढलक्षणा। इति षष्ठः। अनन्तरं प्रत्ययस्य तत्तद्व्यक्तित्वादौ शक्तिः। प्रत्ययस्य तत्तद्व्यक्तित्वादौ शक्तिः प्रकृति प्रत्ययार्थयोः संसर्गः देवतात्वम्। प्रकृति प्रत्ययार्थयोः संसर्गः देवतात्वम् इति सप्तमः। प्रकृति प्रत्ययार्थयोः संसर्गः देवतात्वम् इति सप्तमः। अनन्तरं देवता विशिष्टं देयं प्रत्ययार्थः। देवता विशिष्टं देयं प्रत्ययार्थः। एवं अनन्तरं देवता एवं देवता देयञ्च देवता देयञ्च एकवृन्तगतफलद्वयन्यायेन देवता देयञ्च एकवृन्तगतफलद्वयन्यायेन एकवृन्तगतफलद्वयन्यायेन प्रत्ययार्थः इति नवमः पक्षः। देवता देयञ्च एकवृन्तगतफलद्वयन्यायेन प्रत्ययार्थः इति नवमः। दशमः प्रत्ययस्य देये शक्तिः। प्रत्ययस्य देये शक्तिः देवतायां निरूढलक्षणा। प्रत्ययस्य देये शक्तिः देवतायां निरूढलक्षणा इति दशमः। देये एव प्रत्ययस्य शक्तिः। देये एव प्रत्ययस्य शक्तिः। देये एव प्रत्ययस्य शक्तिः देवतात्वविशिष्टदेवतायां देवतात्वविशिष्टदेवतायां प्रकृतेः निरूढलक्षणा।
देये एव प्रत्ययस्य शक्तिः देवतात्व विशिष्ट देवतायां प्रकृतेः निरूढलक्षणा इति एकादश। अनन्तरं देवतात्वं प्रकृत्यर्थः। देवतात्वं प्रकृत्यर्थः प्रदेयमात्रं प्रत्ययार्थः। प्रदेयमात्रं प्रत्ययार्थः इति द्वादशः। अन्तिमः सम्बन्धित्वेन सम्बन्धिसामान्यं प्रत्ययार्थः। सम्बन्धित्वेन सम्बन्धिसामान्यं प्रत्ययार्थः। आमिक्षादिशब्दाः तद्विशेषबोधकाः। इति त्रयोदश पक्षाः सन्ति। एते एव पक्षाः इत्यपि नास्ति, इतोपि पक्षाः भवितुमर्हन्ति। कुतः एषा वृत्तिः खलु, वृत्तिस्वीकारे तेषाम् आदरः नास्ति। अतः सास्यदेवतादिसूत्रेण प्रथमान्तात् षष्ठ्यर्थे अनादिप्रत्ययाः विधीयन्ते। षष्ठ्यर्थः इदं तु न विस्मर्तव्यं, षष्ठ्यर्थः सम्बन्धः भवति। अतः षष्ठ्यर्थः सम्बन्धः भवति। तथापि तद्धितप्रत्ययस्य सम्बन्धिनि शक्तिः अङ्गीक्रियते। एवम् ऐन्द्रं हविः इत्यादि सामानाधिकरण्यानुरोधात्। तस्मात् देवता उद्देश्येन त्यज्यमानं द्रव्यं, देवता उद्देश्येन त्यज्यमानं द्रव्यं तत्र कारणभूतः मन्त्रो वा कः भवति? प्रत्ययार्थः भवति। देवताविशिष्टं देयं प्रत्ययार्थः। देवताविशिष्टं देयं प्रत्ययार्थः नाम देवता उद्देश्येन त्यज्यमानं द्रव्यं तत्र कारणभूतः मन्त्रः वा तद्धितार्थः भवितुमर्हति। उक्तञ्च प्रत्ययार्थस्य एते पक्षाः सिद्धाः खलु। एते पक्षाः तत्र प्रत्ययार्थस्य एकदेशे प्रकृत्यर्थः विशेषणम् अभेदश्चात्र संसर्गः आग्नेयादो इयं स्थितिः देवतायां प्रदेये च खण्डशः शक्तिरस्तु एकदेशे। अवगतं वा? एकदेशे नाम देवतारूपे तच्च विशेषणम् अभेदेनेत्याह अभेदश्चेति। ननु देवतायाः प्रत्ययार्थ एकदेशत्वात् न प्रकृत्यर्थस्य तत्र अभेदेनाप्यन्वयः इत्याशयेनाह देवतायामिति। तथा च पदार्थेकदेशतैव नास्ति इति भावः। अतः अत्र एते पक्षाः आगताः खलु, एवं रूपेण सिद्धः। न केवलम् एते पक्षाः, इतोपि भवतां शक्तिः स्यात्, निद्रा न स्यात्, उद्बाधा न स्यात्, अन्वेष्टुं शक्याः। एवम् अतः देवताविशिष्टं देयं प्रत्ययार्थः भवति। सास्य देवता इत्यनेन देवताविशिष्टं देयं प्रत्ययार्थः। तत्र तत्र शक्तिकल्पनं किमर्थमिति चेत् इन्द्रशब्दात् इन्द्रपदादेव किं लभ्यते? इन्द्रत्वेन रूपेणेव शक्तिः, देवतात्वेन रूपेण शक्तिः नास्ति इति कृत्वा तत्र पुनः शक्तिकल्पनम् आवश्यकम्। इदानीं तत्रैव पुनः प्रश्नं करोति, ननु अग्न्यादिदेवस्य प्रकृत्येव लाभात् न तत्र शक्तिः कल्प्या। पूर्वोक्तप्रश्नस्य पुनः आग्नेयम् ऐन्द्रं हविः, इन्द्रो देवता अस्य अग्न्यादिदेवस्य प्रकृत्यैव लाभात्
प्रकृत्या नाम अग्नीति प्रकृति पूर्वं यः प्रश्नः कृतः स एव प्रश्नः प्रातिपदिकादेव सिद्धे सति पुनः तत्र प्रत्यये शक्तिकल्पनं किमर्थम् ननु अग्न्यादिदेवस्य प्रकृत्यैव लाभात् न तत्र शक्तिः कल्प्या तत्र नाम प्रत्यये शक्तिः न कल्पनीया तथा नास्ति तत्र किमुक्तम् ऐन्द्रं हविः इत्यादो देवतायाः इन्द्रादि प्रकृत्यैव लाभः अस्ति खलु देवतात्वेन रूपेण भानं नास्ति इति कृत्वा तत्र शक्तिः कल्पिता खलु तदेव पृच्छति न च देवतात्वेन रूपेण उपस्थितये सा नाम शक्तिः कल्प्यते प्रथम प्रश्नः अवगतो वा ननु अग्न्यादिदेवस्य प्रकृत्यैव लाभात् न तत्र प्रत्यये शक्तिकल्पनम् अयुक्तम् तथा नास्ति भोः तत्र इन्द्रत्वेनैव रूपेण शक्तिरस्ति देवतात्वेन रूपेण शक्तिः नास्ति देवतात्वेन रूपेण उपस्थित्यर्थं तत्र प्रत्यये शक्तिकल्पनम् आवश्यकं खलु इति न च वाच्यम् न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते सा नाम लक्षणा कल्प्यते इति न च वाच्यम् कुतः सा कल्प्यते प्रकृतेः लक्षणयैव तथा उपस्थिति संभवात् उपसर्गाणां द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजय प्रत्ययवद् इत्यभिप्रेत्याह उपसर्गाः द्योतकाः जानन्ति वा न वा रेखा अस्ति यद् ज्ञातं तदेव प्रश्नम् उपसर्गाणां द्योतकत्वन इदानीं जयः जयति प्रजयति प्रकृष्टः जयः एवं न वा उपसर्गाणां द्योतकत्वमित्येकः पक्षः तत्र द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजय प्रत्ययवत् इत्यभिप्रेत्याह प्रदेये एव वा शक्तिः प्रकृतेर्वा अस्तु लक्षणा देवतायां निरूढेति सर्वे पक्षा अमी स्थिताः पूर्वं त्रयोदश लिखितवन्तः खलु तदेव वदति प्रदेये एव वा शक्तिः प्रकृतेर्वा अस्तु लक्षणा देवतायां निरूढेति नाम देवतायां निरूढलक्षणा इति लिखितं खलु कस्मिन् प्रत्ययस्य तत्तद्व्यक्तित्वादेव शक्तिः देवतात्वे निरूढलक्षणा देवतायां निरूढेति सर्वे पक्षाः अमी स्थिताः कुत्र भाष्यादिषु अतः तत्र प्रकृत्यैव लाभात् तत्र प्रत्यये शक्तिकल्पनम् आवश्यकं वा न वा इति चेत् न च ऐन्द्रं दधि इत्यादो द्रव्यस्य पदान्तराल्लाभात् कुतः पुनः तत्र प्रत्ययस्य शक्तिः कल्प्यते इति वाच्यम् प्रश्नः कः आसीत् तत्र शक्तिकल्पनं किमर्थम् तत्र इन्द्रत्वेन रूपेण उपस्थितिरस्ति देवतात्वेन रूपेण उपस्थितिः नास्ति तत्र देवतात्वेन रूपेण उपस्थित्यर्थं तत्र शक्तिः कल्पनीया इत्युक्तं खलु तत्र न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तराल्लाभात् कुतः पुनः प्रत्ययस्य तत्र शक्तिः कल्पनीयम् अवगतम् पदान्तरवशादेव द्रव्यस्य लाभः अस्ति पदान्तरवशादेव सर्वत्र द्रव्यस्य लाभात् पुनः तत्र शक्तिकल्पनं किमर्थम् भोजनं करोतु इत्युक्ते भोजनमस्ति इत्यर्थः वा न वा तर्भोजनं करोतु अन्नमस्ति शाकः अस्ति रोटिका अस्ति इति कथनस्य आवश्यकता भवति वा पदान्तराल् लभ्यते एव तत्र शक्तिकल्पनं पुनः कुतः प्रत्यये शक्तिकल्पनं कुतः
ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तराल्लाभात् कुतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यम् इति न च वाच्यम् इति चेत् पदान्तर अश्रवणेऽपि तत्प्रतीतेः ऐन्द्रं दधि इति सामानाधिकरण्याच्च नाम पदान्तर अश्र भवता किमुक्तं पदान्तर अन्यपदात् तद् लभ्यते इत्युक्तं परन्तु पदान्तर अश्रवणेऽपि तत्प्रतीतिः कथं लभ्यते सामानाधिकरण्यात् कुत्र सामानाधिकरण्यम् ऐन्द्रं दधि तत्प्रतीतेः ऐन्द्रं दधि इति सामानाधिकरण्याच्च तत्रापि खलु ऐन्द्रं हविः ऐन्द्रं दधि सर्वत्र सामानाधिकरण्यमस्ति एवं कुत्र का पङ्क्तिरस्ति तत्र ऐन्द्रं हविः इति सामानाधिकरण्यानुरोधात् द्रव्यवाचित्वम् आस्थीयते एवमेव अत्रापि द्रव्यवाचित्वं तु स्वीक्रियते अतः सामानाधिकरण्यानुरोधेन प्रदेये शक्तिः अवश्यं स्वीकर्तव्या सामानाधिकरण्येन प्रदेये एव शक्तिः अवश्यं स्वीकर्तव्या इत्यागतम् अन्यथा अन्यथा नाम सामानाधिकरण्येन प्रदेये यदि शक्तिः न स्यात् सामानाधिकरण्येन प्रदेये यदि शक्तिः न स्यात् तथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात् मीमांसकानां पुनः धात्वर्थस्मरणमस्ति तत्तु महती कथा पंक्ति समन्वयं करोमि तद्वारा तत्र मीमांसकानां कृतामिव कर्तृकर्मादिवाचित्वमस्तु पठितं वा धात्वर्थः अस्मिन् वर्गे आसीत् वा पूर्ववर्गे आसीत् वा सत्रे जातं खलु गतं गतः अतः मीमांसकानां पुनः प्रत्ययस्य देवतात्वमेव अर्थः अस्तु नाम कुत्र अन्यथा इत्यस्य कः अर्थः सामानाधिकरण्यानुरोधेन यदि प्रदेये शक्तिः न स्वीकुर्मः चेत् अयं दोषः अतः मीमांसकानां पुनः प्रत्ययस्य देवतात्वमेव अर्थः अस्तु द्रव्यं पदान्तराल् लभ्यते नाम ऐन्द्रं दधि इत्यादो द्रव्यस्य पदान्तरलाभात् पुनः पुनः तत्र कथं शक्तिः कल्पनीया इति यः अस्ति तस्य द्रव्यं पदान्तराल् लभ्यते एव इति आख्यातस्य कर्तृवद्वाच्यत्वं मास्तु इति कुतो न शक्यते वक्तुं वैपरीत्येन द्रव्यान्तरादेव लभ्यते इति कृत्वा तत्र शक्तिः पुनः किमर्थं कल्पनीया इत्यस्य द्रव्यं पदान्तराल् लभ्यते एव इति आख्यातस्य कर्तृवद्वाच्यत्वं मास्तु इति कल्पने किं बाधकं भवताम् इति दिक् देवतायां देवतात्वरूपेण निरूढा लक्षणा तत्र निरूढा लक्षणा नाम कुत्र आगता निरूढा लक्षणा इति इको एणचि इत्यत्र सूत्रे अनादेशः विहितः सुधी उपास्यः इत्यस्ति सुधी इत्यत्र इक् अस्ति वा कुत्र अस्ति इक् नाम जीवुरुलु अत्र किमस्ति सुधी इत्यस्ति ईकारः अस्ति एवं वा न वा अक्षरसमाम्नाये ह्रस्वाः एव पठिताः अत्र इक् नास्ति दीर्घः अस्ति तर्हि कथमत्र चेत् प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा प्रत्याहारेषु तद्वाच्यवाच्ये तच्छब्देन प्रत्याहारः तद्वाच्याः ह्रस्वाः तद्वाच्यवाच्याः दीर्घप्लुतादयः प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा
तच्छब्देन प्रत्याहारः ग्राह्यः तद्वाच्याः ह्रस्वाः तद्वाच्यवाच्याः दीर्घादयः अतः सुधी इत्यत्र सिद्ध्यति। तत्र किं प्रमाणम्? ल्वादिभ्यः इति सूत्रमस्ति। किं सूत्रम्? ल्वादिभ्यः, लू आदिभ्यः इत्यस्ति। लू इत्यत्र किमस्ति? इक् नास्ति, ऊ दीर्घः अस्ति, ई ऊ रुलु नास्ति, परन्तु तथापि अत्र यणादेशः कृतः पाणिनिमहर्षिणा। तर्हि कथं युज्यते? अतः ल्वादिभ्यः इति निर्देशात् प्रत्याहारेषु तद्वाच्यवाच्ये निरूढा लक्षणा इति ज्ञायते। देवतायां देवतात्वेन रूपेण निरूढा लक्षणा। तर्हि निरूढलक्षणा नाम का इति चेत् अनुपपत्तिज्ञानापूर्वकत्वम् अनादिप्रयोगावच्छिन्नत्वं वा तत्त्वम्। अनुपपत्तिज्ञानापूर्वकत्वम् अनादिप्रयोगावच्छिन्नत्वं वा निरूढात्वम्। निरूढलक्षणा नाम अर्थः वक्तव्यः, न्यायपरिष्काररीत्या वदति। अनुपपत्तिज्ञान अपूर्वकत्वम् अनादिप्रयोगावच्छिन्नत्वं वा निरूढात्वं भवति। निरूढलक्षणायाः लक्षणं भवति। अनयैव रीत्या अन्यत्राप्यवधेयमित्याह। अनयैव रीत्या अन्यत्रापि नाम सूत्रं किमस्ति? ऐन्द्रं हविः इत्यत्र सास्य देवता इत्यत्रैव या रीतिः आश्रिता सैव रीतिः अन्यतद्धितेष्वपि आश्रयणीया। अनयैव रीत्या अन्यत्रापि अवधेयमित्याह। कुत्र? क्रीडायां नः तदस्यास्तीत्यादावेशैव दिक् स्मृता वस्तुतो वृत्तिरेवेति नात्र अतीव प्रयत्यते। क्रीडायां नः तदस्यां प्रहरणमिति क्रीडायां नः तदस्यां प्रहरणमिति क्रीडायां नः इति सूत्रमस्ति। इत्यत्र प्रहरणविशिष्टा क्रीडा प्रहरणक्रीडा क्रीडा मात्रं वा? तदस्यां प्रहरणमिति क्रीडायां नः इति सूत्रम्। एवं क्रीडायां नः तदस्य अस्तीत्यादावेशदिक् स्मृतः आदिशब्देन सोऽस्य निवासः सः अस्य निवासः। उदाहरणं किमस्ति? सास्य निवासः सोऽस्य निवासः इत्यत्र कश्चन जनपदः भवति खलु, तस्य निवासः अदूरभवश्च ओरयु तोश्च बह्वजङ्गात्। एकवारं पश्यन्तु स्वस्य निवासः इत्यस्य उदाहरणं किमिति। तत्तु सास्मिन् पौर्णमासी इति। जनपदः निवासः अस्य जानपदः, जनपदः निवासः अस्य जानपदः। गृहं गत्वा पश्यन्तु, सिद्धान्तकौमुद्यां तद्धितप्रकरणे भवति, तत् दृष्ट्वा आगच्छन्तु। तदस्यां प्रहरणमिति क्रीडायां नः इत्यत्र प्रहरणविशिष्टा क्रीडा प्रहरणक्रीडा क्रीडामात्रं वा अर्थः। आदिना सोऽस्य निवासः सास्मिन् पौर्णमासीति संज्ञायां सा अस्मिन् पौर्णमासीति संज्ञायाम्। एवं तदस्यास्त्यस्मिन् इति मतुप्, तद अस्यास्ति अस्मिन्नस्ति इत्यर्थे मतुप् प्रत्ययः। गोमान् यवमान् अस्तिमान् इत्यादयः इत्यादिकं संगृह्यते। आदिपदेन इत्यादिकं संगृह्यते। वस्तुतः वृत्तिरेवेति न अत्र अतीव प्रयत्यते। नाम अत्र पूर्वं त्रयोदश्यः व्युत्पत्तयः प्रदर्शिताः खलु। तत्र अनेके पक्षाः अपि स्वीकर्तुं शक्याः। कुतः? एषा वृत्तिः
अतः वृत्तिनिरूपणावसरे महान् आदरः नास्ति इति स्वयं वदति। वस्तुतः वृत्तिरेवेति न अत्र अतीव प्रयत्यते। वस्तुतः अत्र वृत्तिरेवेति न अत्र अतीव प्रयत्यते। वृत्तिमात्रे अतिरिक्तशक्तेः समर्थः पदविधिः इति सूत्रात् किमस्ति सूत्राल्लाभात् उक्तः विचारः शास्त्रान्तरीये स्तः तद्रीत्यैवोक्तः। समर्थः पदविधिः वृत्तिमात्रे अतिरिक्तशक्तेः। वृत्तिः नाम प्रवृत्तिसमासवृत्तिः कृद्वृत्तिः तद्धितवृत्तिः। समर्थः पदविधिः सामर्थ्यं द्विविधम् एकार्थीभावरूपसामर्थ्यं विपेक्षारूपसामर्थ्यमिति सूत्रलाभात् उक्तः विचारः शास्त्रान्तरीये सह तद्रीत्यैव उक्तः। ये मीमांसकाः वस्तुतः अस्मिन् विषये तद्धितार्थनिरूपणावसरे मीमांसके स्थाकमेव महान् विरोधः अस्ति। नैयायिके स्थाकविरोधः तत्र नास्ति। शास्त्रान्तरीये सह तद्रीत्यैव उक्तः। आरोपित प्रकृति प्रत्यय धर्ममादाय वा आरोपित प्रकृति प्रत्यय आरोपित प्रकृति प्रत्ययार्थमादाय वा उक्तं खलु। आरोपित प्रकृति प्रत्ययार्थमादाय वा पूर्वमुक्तं खलु कथं वृत्तिः भवति एकार्थी भावः समास एव भवति इति चिन्तितं खलु। वस्तुतः विशिष्टशक्ति एव अर्थोपस्थितिरित्याह। विशिष्टशक्तिः नाम समुदायशक्तिः। समुदायशक्तिरेव विशिष्टोपकारकः भवति। अतः क्रीडायां नः तदस्यास्तीत्यादावेशदिक् स्मृता वस्तुतो वृत्तिरेवेति न अत्र अतीव प्रयत्यते। तदस्यां प्रहरणमिति क्रीडायां नः इत्यत्र प्रहरणविशिष्टा क्रीडा प्रहरणक्रीडा क्रीडामात्रं वा अर्थः। आदिना सः अस्य निवासः सास्मिन् पौर्णमासीति संज्ञायां तदस्यास्त्यस्मिन्निति मत् इत्यादिकं संगृह्यते। कुतः वृत्तिमात्रे अतिरिक्तशक्तेः समर्थपदविधिः इति सूत्राल्लाभात् उक्तः विचारः शास्त्रान्तरीये सह तद्रीत्यैव उक्तः। आरोपित प्रकृति प्रत्ययार्थमादाय वा वस्तुतः विशिष्टशक्ति एव अर्थोपस्थितिः इत्याह वस्तुतः इति। एवञ्च देवता विशिष्टं देयमेव प्रत्ययार्थः भवति इति अत्र सामान्यः अर्थः। अवगमनं जातं वा न वा इति अन्यः विषयः, परन्तु कुत्र कुत्र छित्त्वा पठनीयमिति ज्ञातव्यम्। कः पठति? पठ व्यक्तायां वाचि। पठ व्यक्तायां वाचि। अथ देवता प्रत्ययार्थ निर्णयः। सास्य देवता इत्यत्र देवता विशिष्टं देयं प्रत्ययार्थः। ऐन्द्री वैश्वदेवी इत्यादौ इन्द्रादेः देवतात्व उपस्थापकान्तराभावात् तेन रूपेण उपस्थितये शक्तिकल्पनावश्यकत्वात् अतएव आमिक्षां देवतायुक्तां वदत्येवैष तद्धितः आमिक्षापदसान्निध्यात् तस्यैव विषयार्पणम् इति। केवलाद्देवतावाचि तद्धितोऽग्नेः समुच्चरन् नान्ययुक्तोऽग्निदैवत्य प्रतिपादयितुं क्षमः इति च मीमांसकैः अपि उक्तं। सम्यक्तया न दृश्यते। इत्याशयेनाह प्रत्ययार्थस्य एकदेशे प्रकृत्यर्थो विशेषणम् अभेदश्चात्र संसर्गे आग्नेयाद्यं स्थितिः देवतायां प्रदेये च खण्डशः शक्तिरस्तु वा एकदेशे देवता रूपे तच्च विशेषणम् अभेदेन इत्याह अभेदश्च इति। ननु देवतायाः
प्रत्यय आर्यस्य एकदेशत्वात् न प्रकृत्यर्थस्य तत्र अभेदेनापि अन्वय इत्याशयेन आह देवतायाम् इति। तथा च पदार्थैकदेशतैव नास्ति इति भावः। ननु अग्न्यादिदेवस्य प्रकृत्यैव लाभान् न तत्र शक्तिः कल्प्या न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते। प्रकृतेः लक्षणायैव तथोपस्थिति समभा तथा उपस्थिति सभवात् उपसर्गाणां द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजय प्रत्ययवद् इत्यभिप्रेत्याह प्रदेय एव वा शक्तिः प्रकृतेर्वास्तु लक्षणा देवतायां निरूढेति सर्वे पक्षा अमिस्थिताः। न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तराल्लाभात् कुतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यम्। पदान्तरश्रवणेऽपि तत्प्रतीतेः ऐन्द्रं दधि इति सामानाधिकरण्याच्च। अन्यथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात्। मीमांसकानां पुनः प्रत्ययस्य देवतात्वम् एव अर्थोऽस्तु। द्रव्यं पदान्तरलभ्यः एव इति आख्यातस्य कर्तृवद्वाच्यत्वं मास्तु इति कुतः न शक्यते वक्तुम् इति दिक्। देवतायां देवतात्वेन रूपेण निरूढेति अनुपपत्तिज्ञानापूर्वकत्वम् अनादिप्रयोगावच्छित्वं वा तत्त्वम् इति भावः। अनयैव रीत्या अन्यत्रापि अवधेयमित्याह। क्रीडायां नस्तदस्यास्तीत्यादावेशैव दिक् स्मृता वस्तुतो वृत्तिरेवेति नात्रातीव प्रयत्यते। तदस्यां प्रहरणमिति क्रीडायां णः इत्यत्र प्रहरणविशिष्टा क्रीडा प्रहरणक्रीडे क्रीडा मात्रं वा अर्थः। आदिना सोऽस्य निवासः सास्मिन् पौर्णमासीति तदस्यास्त्यस्मिन्निति मतुप् इत्यादिकं सङ्गृह्यते। वृत्तिमात्रे अतिरिक्तशक्तेः समर्थः पदविधिः इति सूत्रात् लाभात् उक्तः विचारः शास्त्रान्तरीयैः सह तद्रीत्यैव उक्तः। आरोपित प्रकृति प्रत्ययार्थम् आदाय वा। वस्तुतः विशिष्ट शक्त्यैव अर्थोपस्थितिरित्याह वस्तुत इति। शब्दकारी अयं मानवकः जानन्ति। शब्दकारी अयं मानवकः शब्दं मा कुरु। छात्राः कोलाहलं कुर्वन्ति खलु एवमेवमेवं कुर्वन्ति अन्ते उपविश्य अयं मानवकः शब्दकारी शब्दं मा कुरु। अयं मानवकः मैक् शब्दकारी तस्य बहूनि नामानि वर्तन्ते। महाभाष्ये शब्दकारी अयं मानवकः शब्दं कुरु शब्दं मा कुरु। मा शब्दिकः मा शब्दं कुरु इति यः वदति सः मा शब्दिकः। नाम डोंट मेक नॉइस इति यः वदति सः मा शब्दिकः। अथ देवता प्रत्ययार्थ निर्णयः। आस्य देवता इत्यत्र देवता विशिष्टं देयं प्रत्ययार्थः। ऐन्द्री वैश्वदेवी इत्यादौ इन्द्रादेः देवतात्व उपस्थापकान्तराभावात् तेन रूपेण उपस्थितये शक्तिकल्पना आवश्यकत्वात्। अतएव आमिक्षान् देवतायुक्तां वदत्येवैष तद्धितः। आमिक्षा पदसान्निध्यात् तस्यैव विषयापनम् इति। केवलाद्देवतावाची तद्धितोऽग्नेः समुच्चरन् नान्ययुक्तोऽग्निदैवत्य प्रतिपादयितुं क्षमः इति च। मीमांसकैः अपि उक्तम् इत्याशयेन आह।
प्रत्ययार्थस्य एकदेशे प्रकृत्यर्थो विशेषणम् अवेदश्चात्र संसर्गे आग्नेयादा वियं स्थितिः देवतायां प्रदेये च खण्डशः शक्तिः अस्तु वा एकदेशे देवतारूपे तच्च विशेषणम् अभेदेन इत्याह अभेदश्चेति ननु देवतायाः प्रत्ययार्थस्य एकदेशत्वात् न प्रकृत्यर्थस्य तत्र अभेदेनापि अन्वयः इत्याशयेन आह देवतायाम् इति तथा च पदार्थैकदेशता एव नास्ति इति भावः ननु अज्ञादिदेवस्य प्रकृत्यैव लाभात् न तत्र शक्तिः कल्प्या न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते प्रकृतेः लक्षणया एव तथोपस्थितिसम्भवात् उपसर्गाणां द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजयप्रत्ययवत् इति अभिप्रेत्य आह प्रदेय एव वा शक्ति प्रकृतेर्वास्तु लक्षणा देवताया निरोधेति सर्वे पक्षा अमी स्थिताः न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तरात् लाभात् इतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यम् पदान्तरा श्रवणेपि तत्प्रतीतेः ऐन्द्रं दधि इति सामानाधिकरणाच्च अन्यथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात् मीमांसकानां पुनः प्रत्ययस्य देवतात्वम् एव अर्थोऽस्तु द्रव्यं पदान्तरात् लभ्यम् एव इति आख्यातस्य कर्तृवत् वाच्यत्वं मा अस्तु इति कुतो न शक्यते वक्तुम् इति दिक् देवतायां देवतात्वेन रूपेण निरूढेति अनुपपत्ति ज्ञानापूर्वकत्वम् अनादिप्रयोगावच्छित्वं वा तत्त्वमिति भावः अनयैव रीत्या अन्यत्रापि अवधेयम् इत्याह क्रीडायां नस्तदस्यास्ति इत्यादावेशैव दिक् स्मृता वस्तुतो वृत्तिरेवेति नात्रातीव प्रयत्यते तदस्यां प्रहरणमिति क्रीडायां रणः इत्यत्र प्रहरण विशिष्टा क्रीडा प्रहरण क्रीडे क्रीडामात्रं वार्थः आदिना स्वस्य निवासः तास्मिन् पौर्णमासीति तदस्यास्त्यस्मिन्निति मतुः इत्यादिकं संगृह्यते वृत्तिमात्रे अतिरिक्तशक्तेः समर्थः पदविधिः इति सूत्रात् लाभात् उक्तो विचारः शास्त्रान्तरीयैः सह तद्रीत्यैव उक्तः आरोपित प्रकृति प्रत्ययार्थम् आदाय वा वस्तुतः विशिष्ट शक्त्यैव अर्थोपस्थितिः इत्याह वस्तुतः इति अथ देवता प्रत्यार्थ निर्णयः हास्य देवता इत्यत्र देवता विशिष्टं देयं प्रत्यार्थः ऐन्द्री वैश्वदेवी इत्यादौ इंद्रादेः देवतात्वोपस्थापकान्तरा भावात् तेन रूपेण उपस्थितये शक्तिकल्पना आवश्यकत्वात् अतएव आमीक्षां देवतायुक्तां वदत्यैवेष तद्धितः आमीक्षापद सान्निध्यात् तस्यैव विषयापणम् इति केवल देवतावाची तदितोग्ने समुच्चरन् नान्ययुक्तोऽपि अग्निदैवत्य प्रतिपादयितुं क्षमः इति च मीमांसकैः अपि उक्तम् इत्याशयेन आह प्रत्यार्थस्यैकदेशे प्रकृत्यर्थो विशेषणम् अभेदश्च अत्र संसर्गे आग्नेयादाव व्यं स्थितिः देवतायां प्रदेये च खण्डश शक्तिरस्तु वा एकदेशे देवतारूपे तच्च विशेषणम् अभेदेन इत्याह अभेदश्च इति ननु देवतायाः प्रत्ययार्थस्य एकदेशत्वात् न प्रकृत्यर्थस्य तत्र अभेदेनापि अन्वयः इत्याशयेन आह देवतायाम् इति तथा च पदार्थैकदेशतया देशता एव नास्ति इति भावः ननु अग्न्यादिदेवस्य प्रकृत्या एव लाभान् न तत्र शक्तिः कल्प्या न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते प्रकृतिर्लक्षणया एव तथोपस्थिति संभवात् उपसर्गाणां द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजयप्रत्ययवद् इति अभिप्रेत्य आह प्रदेय एव वा शक्ति प्रकृतेर्वास्तु लक्षणा
देवतायां निरूढेति सर्वे पक्षा अमिस्थिताः। न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तराल्लाभात् कुतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यम्। पदान्तराश्रवणे अपि तत्प्रवृत्तेः ऐन्द्रं दधि इति समानाधिकरणाच्च अन्यथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात्। मीमांसकानां पुनः प्रत्ययस्य देवतात्वम् एव अर्थः अस्तु द्रव्यं पदान्तराल् लभ्य एव इति आख्यातस्य कर्तृवद्वाच्यत्वं मास्तु इति कुतो न शक्यते वक्तुमिति देवतायां देवतात्वेन रूपेण निरूढा इति अनुपपत्तिज्ञानपूर्वकत्वम् अनादिप्रयोगावच्छित्वं वा तत्त्वम् इति भावः। अनया एव रीत्या अन्यत्रापि अवधेयमित्याह क्रीडायां न तदस्यास्ति इत्यादावेशैव दिक्स्मृता वस्तुतोद्वृत्तिरेवेति नात्रातीव प्रयत्यते। तदस्यां प्रहरणम् इति क्रीडायां मनः इत्यत्र प्रहरणविशिष्टा क्रीडा प्रहरणक्रीडे क्रीडामात्रं वार्थः। आदिना स्वस्य निवासः तास्मिन् पौर्णमासी इति तदस्य अस्ति अस्मिन्निति मतु इत्यादिकं संगृह्यते। वृत्तिमात्रे अतिरिक्तशक्तेः समर्थपदविधि इति सूत्राल्लाभात् उक्तो विचार शास्त्रान्तरीयैः सह तद्रीत्या एव उक्तः। आरोपित प्रकृतिप्रत्ययार्थम् आदाय वा वस्तुतः विशिष्टशक्त्या एव अर्थोपस्थितिः इत्याह वस्तुतः इति। अतः देवता प्रत्ययार्थ निर्णयः। सास्य देवता इत्यत्र देवता विशिष्टं देयं प्रत्ययार्थः। इंद्री वैश्वदेवी इत्यादौ इंद्रादेर्देवतात्वोपस्थापकान्तरा भावात् तेन रूपेण उपस्थितये शक्तिकल्पना आवश्यकत्वात्। अतएव आमिक्षां देवतायुक्तां वदत्येवैष तद्धितः आमिक्षापदसान्निध्यात् तस्यैव विषयापनम् इति। केवलात् देवतावाचि तद्धितोऽग्नेः समुच्चरन् नान्ययुक्तोऽग्निदैवत्य प्रतिपादयितुं क्षमः इति च मीमांसकैः अपि उक्तम् इत्याशयेन आह। प्रत्ययार्थस्यैकदेशे प्रकृत्यर्थो विशेषणम् अभेदश्चात्र संसर्गः आग्नेयादायं स्तुतिः। देवतायां प्रदेये च खण्डशः शक्तिरस्तु वा एकदेशे देवतारूपे तच्च विशेषणम् अभेदेन इत्याह अभेदश्च इति। ननु देवतायाः प्रत्ययार्थस्य एकदेशत्वात् न प्रकृत्यर्थस्य तत्र अभेदेन अपि अन्वयः इत्याशयेन आह देवतायाम् इति। तथा च पदार्थैकदेशतया एव नास्ति इति भावः। ननु अग्न्यादिदेवस्य प्रकृत्या एव लाभात् न तत्र शक्तिः कल्प्या न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते। प्रकृतेः लक्षणया एव तथा उपस्थिति संभवात्। उपसर्गाणां द्योतकत्वने प्रजयति इत्यत्र प्रकृष्टजय प्रत्ययवत् इत्यभिप्रेत्य प्रदेय एव सा शक्तिः प्रकृतेर्वास्तु लक्षणा देवतायां निरूढेति सर्वे पक्षा अमीस्थिताः। न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तराल्लाभात् कृतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यम्। पदान्तराश्रवणेऽपि तत्प्रतीतेः ऐन्द्रं दधि इति समानाधिकरण्याच्च अन्यथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात्। मीमांसकानां पुनः प्रत्ययस्य देवतात्वम् एव अर्थःस्तु द्रव्यं पदान्तरात् लभ्यः एव इति आख्यातस्य कर्तृवत् वाच्यत्वं मास्तु इति कुतो न शक्यते वक्तुम् इति दिक्। देवतायां देवतात्वेन रूपेण निरूढेति अनुपपत्तिज्ञानपूर्वकत्वम् अनादिप्रयोगावच्छिन्नत्वं वा तत्त्वम् इति भावः। अनया एव रीत्या अन्यत्रापि अवधेयम् इत्याह। क्रीडायां नस्तदस्यास्तीत्यादावेशैव दिक्स्मृता वस्तुतो वृत्तिरेवेति नात्रातीव प्रयत्यते। तदस्यां प्रहरणम् इति क्रीडायान्नः इत्यत्र प्रहरणविशिष्टा क्रीडा प्रहरणक्रीडे क्रीडामात्रं वार्थः। आदिना स्वस्य निवासः सास्मिन् पौर्णमासीति तदस्यास्तस्मिन्निति मतुप् इत्यादिकं संगृह्यते। वृत्तिमात्रे अतिरिक्तशक्तेः
समर्थः पदविधि इति सूत्रात् लाभात् उक्तो विचारः शास्त्रान्तरीयैः सह तद्रीत्या एव उक्तः आरोपित प्रकृति प्रत्ययार्थम् आदाय वा वस्तुतः विशिष्ट शक्त्या एव अर्थोपस्थिति इत्याह वस्तुतः इति। देवता प्रत्ययार्थ निर्णय शास्य देवता इत्यत्र देवताविशिष्टं देयं प्रत्ययार्थः ऐन्द्री वैश्वदेवी इत्यादौ इन्द्रादेः देवतात्व उपस्थापकान्तराभावात् तेन रूपेण उपस्थितये शक्तिकल्पना आवश्यकत्वात् अतएव आमीक्ष्ण्यान् देवता युक्तं पदत्येवैष तद्धितः आमीक्ष्णा पदसान्निध्यात् तस्यैव विषयापनम् इति केवलात् देवतावाची तद्धितोऽग्नेः समुच्चरन् नान्य उक्तोऽग्नि दैवत्य प्रतिपादयितुं क्षमः इति च क्षमा क्षमा मीमांसकैः अपि उक्तम् इति आशयेन आह प्रत्ययार्थस्य एकदेशे प्रकृत्यार्थो विशेषणम् अभेदश्च अत्र संसर्गे अग्नेयादचियं स्थितिः देवतायां प्रत्यये च खण्डशः शक्तिरस्तु वा एकदेशे देवता रूपे तच्च विशेषणम् अभेदेन इत्याह अभेदश्च इति ननु देवतायाः प्रत्ययार्थस्य एकदेशत्वात् न प्रकृत्यार्थस्य तत्र अभेदेन अपि अन्वय इति आशयेन आह देवतायाम् इति तथा च पदार्थैकदेशता एव नास्ति इति भावः ननु अज्ञादिदेवस्य प्रकृत्यैव लाभात् न तत्र शक्तिः कल्प्या न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते प्रकृतेः लक्षणैव तथोपस्थितिः सम्भवात् उपसर्गाणां द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजय प्रत्यय वदिति अभिप्रत्याह हृदय एव वा शक्तिः प्रकृतेर्वास्तुलक्षणा देवतायां निरूढेति सर्वे पक्षा अमीस्थिताः न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तरात् लाभात् कुतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यं पदान्तराश्रयणे अपि तत्प्रतीतेः ऐन्द्रं दधि इति सामानाधिकरण्याच्च अन्यथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात् मीमांसकानां पुनः प्रत्ययस्य देवतात्वम् एव अर्थो अस्तु द्रव्यं पदान्तरात् लभ्य एव इति आख्यातस्य कर्तृवत् वाच्यत्वं मा अस्तु इति कुतो न शक्यते वक्तुमिति दिक् देवतायां देवतात्वेन रूपेण निरूढेति अनुपपत्ति ज्ञानपूर्वकत्वम् अनादि प्रयोगावच्छित्वं वा तत्त्वमिति भावः अनया एव रीत्या अन्यत्र अपि अवधेयम् इत्याह क्रीडायां न तदस्यास्ति इत्यादि एव एष दिगस्मिता वस्तुतो विक्तिरेवति नात्रातीव प्रयत्यते तदस्यां प्रहरणम् इति क्रीडायां नः इत्यत्र प्रहरणविशिष्टा क्रीडा क्रीडा मात्रं वा अर्थः आदिना सो अस्य निवासः तास्मिन् पौर्णमासि इति तदस्य अस्ति
अस्मिन् इति मतु इत्यादिकं संगृह्यते। वित्तिमात्रे अतिरिक्तशक्तेः समर्थः पदविधिः इति सूत्रात् लाभात् उक्तो विचारः शास्त्रान्तरीयैः सह तदित्यैव उक्तः। आरोपितो प्रकृति प्रत्ययार्थम् आदाय वा वस्तुतो विशिष्ट शक्तैव अर्थ उपस्थिति इति आह वस्तु इति। अथ देवता प्रत्यार्थ निर्णय। सास्य देवता इत्यत्र देवता विशिष्टं ध्येयं प्रत्यार्थः। ऐन्द्री वैश्वादेवी इत्यादौ ऐन्द्री वैश्वादेवी इत्यादौ इंद्रादेः देवतात्वोपस्थापकान्तराभावात् तेन रूपेण उपस्थितये शक्तिकल्पना आवश्यकत्वात्। अतएव आमिक्षां देवतायुक्तां वदत्येवैष तद्धितः। आमिक्षापदसान्निध्यात् तस्यैव विषयार्पणम्। केवलादेवतावाची तद्धितोऽग्निः समुच्चरन् नान्ययुक्तोऽग्निदेवत्य प्रतिपादयितुं क्षमः इति च। मीमांसकैरप्युक्तम् इति आशयेन आह प्रत्यार्थस्यैकदेशे प्रकृत्यर्थो विशेषणम् अभेदश्चात्र संसर्गे आग्नेयादा वियं स्थितिः। देवतायां प्रदेये च खण्डश शक्तिरत्वा एकदेशे देवतारूपे तच्च विशेषणम् अभेदेन इत्याह अभेदश्च इति। ननु देवतायाः प्रत्यार्यस्य एकदेशत्वान् न प्रकृत्यर्थस्य तत्र अभेदेन अपि अन्वय इत्याशयेन आह देवतायाम् इति। तथा च पदार्थैकदेशतैव नास्ति इति भावः। ननु अग्न्यादिदेवस्य प्रकृत्यैव लाभान् न तत्र शक्तिः कल्प्या न च देवतात्वेन रूपेण उपस्थितये सा कल्प्यते। प्रकृतेः लक्षणैव तथोपस्थितसंभवात् उपसर्गाणां द्योतकत्वनये प्रजयति इत्यत्र प्रकृष्टजयप्रत्ययवत् इत्यभिप्रेत्याह। प्रदेय एव वा शक्तिः प्रकृतेर्वास्तुलक्षणा देवतायां निरूढेति सर्वे पक्षा अमी स्थिताः। न च ऐन्द्रं दधि इत्यादौ द्रव्यस्य पदान्तराल्लाभात् कृतः कुतः पुनः प्रत्ययस्य तत्र शक्तिः कल्प्यते इति वाच्यम्। पदान्तराश्रवणेऽपि तत्प्रतीतेः ऐन्द्रं दधि इति सामानाधिकरण्याच्च अन्यथा आख्यातस्यापि कर्तृकर्मवाचित्वं न स्यात्। मीमांसकानां पुनः प्रत्ययस्य देवतात्वम् एवार्थस्तु द्रव्यं पदान्तराल्लभ्य एवेति आख्यातस्य कर्तृवत् वाच्यत्वं मा अस्तु इति कुतो न शक्यते वक्तुम् इति दिक्। देवतायां देवतात्वेन रूपेण निरूढेति अनुपपत्तिज्ञानापूर्वकत्वम् अनादिप्रयोगावच्छिन्नत्वं वा तत्त्वम् इति भावः। अनया एव रीत्या अन्यत्रापि अवधेयमित्याह। क्रीडायां तदस्यास्तीत्यादौ एषैव दिक् स्मृता। वस्तुतो वृत्तिरेवेति नात्रातीव प्रयत्यते। तदस्यां प्रहरणम् इति क्रीडायाण्णः इत्यत्र प्रहरण विशिष्टा क्रीडा क्रीडा मात्रं वार्थः। आदिना सोऽस्य निवासः सास्मिन् पौर्णमासीति
तदस्यास्त्यस्मिन्निति मतु इत्यादिकं संगृह्यते। वृत्तिमात्रे अतिरिक्तशक्तेः समर्थः पदविधिः इति सूत्राल्लाभाद् उक्तो विचारः शास्त्रान्तरीयैः सह तद्रीत्या एवोक्तः। आरोपित प्रकृति प्रत्ययार्थमादाय वा वस्तुतः विशिष्टशक्त्यैव अर्थोपस्थितिरित्याह वस्तुत इति। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।